भवान किम करोति अहम् दधिकं चोरयामि गिरि गिरि काया काया भवान कुत्र गच्छति अहम् ग्रंथालये पुस्तकं खादितुं गच्छामि भोः कति मिष्ठान्नानि सन्ति एकं मिष्ठान्नम् अस्ति अस्ति शून्यं मिष्ठान्नम् अस्ति कन्दुकं रमसि वा अस्तु अहं निद्रां कर्तुम् इच्छामि कन्दुकं ददातु जागरणानन्तरं ददामि कदा उत्तिष्ठसि एकघण्टायाः वा एकदिनस्य वा एकवर्षस्य अनन्तरम् अहं न जानामि Giri giri kaya kaya pop pop pop